Oh ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय ॐ गुरुर्ब्रह्मा गुरुर्विष्णो गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः ॐ श्रीं ह्रीं सरस्वत्यै नमः ॐ श्रीं ह्रीं सरस्वत्यै नमः ॐ श्रीं ह्रीं सरस्वत्यै नमः हरिः तत्सत् श्रीगुरुभ्यो नमः हरि ओं अण्ड् वेल्कम् टु अनदर् सेशन् आफ् गीतायोग Today, let us practice 2.4, 5, and 6. As usual, you will hear Padmaji's voice. After that, I'll be repeating. So, you also please repeat on mute. Let us begin. Arjuna. Arjuna. Uvacha. Uvacha. Katham. Katham. Bhishmam. Bhishmam. अहम अहम संख्य संख्य द्रोणम द्रोणम च च मधुसूदन मधुसूदन इशुभिहि इशुभिहि प्रतियोत्स्यामि प्रतियोत्स्यामि पूजा पूजा अर्ौ अर्ह अरि सुदन सुदन अर्जुन उवाच अर्जुन उवाच कथम संख्ये, कथम संख्ये, द्रोणं च मधुसूदन द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि इषुभिः प्रतियोत्स्यामि पूजार्हवरिसूदन पूजार्हा अर्जुन उवाच अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हावरिसूदन इषुभिः प्रतियोत्स्यामि पूजार्हवरिसूदन अर्जुन उवाच कथं भीष्ममहं संखे द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हवरिषूदन अर्जुन उवाच कथं भीष्ममहं संख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हवरिषूदन अर्जुन से O oh, Madhusudana, how can I shoot arrows in battle on men like Bhishma and Dronacharya who are worthy of my worship, O oh, Arisudana? Here Krishna is referred as Madhusudana and Arisudana. Madhusudana is one who killed Madhurakshasa whereas Arisudana is destroyer of enemies. Arjunanu Helidanu ಓ ಮಧುಸೂದನೇ ನನ್ನ ಪೂಜೆಗೆ ಅರ್ಹರಾದ ಭೀಷ್ಮ ಮತ್ತು ದ್ರೋಣಾಚಾರ್ಯರಂತಹ ಪುರುಷರ ಮೇಲೆ ನಾನು ಹೇಗೆ ಬಾಣಗಳನ್ನು ಬಿಡಲಿ ಅರಿಸೂದನನೆ ಇಲ್ಲಿ ಕೃಷ್ಣನನ್ನು ಮಧುಸೂದನ ಮತ್ತು ಅರಿಸೂದನ ಎಂದು ಸಂಬೋಧಿಸಲಾಗಿದೆ ಮಧುಸೂದನ ಎಂದರೆ ಮಧುರಾಕ್ಷಸನನ್ನು ಕೊಂದವನು ಅರಿಸೂದನ ಎಂದರೆ ಶತ್ರುನಾಶಕ ಎಂದು ಗುರುನ್ ಗುರುನ್ ಹತ್ವಾ ಹತ್ವ ಹಿ ಹಿ ಮಹಾ महा अनुभावान अनुभावान श्रेयः श्रेयः भोक्तुम भोक्तुम भैक्ष्यम भैक्ष्यम अपि अपि इह इह लोके लोके हत्वा हत्वा अर्थ अर्थ कामान कामान तु तु गुरुन गुरुन इह इह एव एव भुंजीय भुंजीय भोगान भोगान रुधिर रुधिर प्रदिग्धान प्रदिग्धान गुरु नहत्वाहि महानुभावान गुरु नहत्वाहि महानुभावान श्रेयो भोक्तुम भैक्ष्यमपि हलोके

जीय भोगान रुधिर प्रदिग्धान गुरुन हत्वा हि महानुभावान श्रेयो भोक्तुम भैक्ष्यम हलोके लोके गुरुन हत्वा हि महानुभावान श्रेयो भोक्तुम भैक्षमपीह लोके हत्वार्थकामान्स्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् हत्वार्थकामान्स्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् गुरुन हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्यमपि हलोके हत्वार्थ कामांस्तु गुरुनि हैव भुञ्जीय भोगान् रुधिर प्रदिग्धान् गुरुन हत्वा

ಲೈಫ್ ಬೈ ಕಿಲ್ಲಿಂಗ್ ದೀಸ್ ನೋಬಲ್ ಎಲ್ಡರ್ಸ್ ಹೂ ಆರ್ ಮೈ ಟೀಚರ್ ನನ್ನ ಗುರುಗಳಾದ ಈ ಉದಾತ್ತ ಹಿರಿಯರನ್ನು ಕೊಂದು ಜೀವನವನ್ನು ಆನಂದಿಸುವುದಕ್ಕಿಂತ ಭಿಕ್ಷಾಟನೆಯಿಂದ ಈ ಜಗತ್ತಿನಲ್ಲಿ ಬದುಕುವುದು ಉತ್ತಮ ನಾವು ಅವರನ್ನು ಕೊಂದರೆ ನಾವು ಅನುಭವಿಸುವ ಸಂಪತ್ತು ಮತ್ತು ಸಂತೋಷಗಳು ರಕ್ತದಿಂದ ಕಲುಷಿತವಾಗುತ್ತವೆ ವಿದ್ಮಹ.

नह जयेयुहु जयेयुहु यान यान एव एव हत्वा हत्वा न न जीजी विशामह जीजी जी विशामह ते ते अवस्थिताह

स्थिता प्रमुखे धात राष्ट्र प्रमुखे धात राष्ट्र न चैतम कथर नो गरीयो यद्वा जेम न चैतम कतरन्नो गरीयो यद्वा जयेम यदि वा नो जयेयुः यानेव हत्वा न जिजीविषाम स्तेवस्थिताः प्रमुखे धार्तराष्ट्राः यानेव हत्वा नजिजीविषा स्थिता प्रमुखे धातराष्ट्र न चैतरनो गरी यद्वा जये मिवानो वहत शाम स्तेवस्थिताः प्रमुखे धार्तराष्ट्राः न चैतद्विद्मः कतरन्नो गरीयो यद्वा जयेम यदि वा नो जयेयुः याने वहत्वा किलिंग देम वी विट डिजायर टू लिव ये ಈ ಯುದ್ಧದ ಯಾವ ಫಲಿತಾಂಶವೂ ನಮಗೆ ಯೋಗ್ಯವಾಗಿದೆ ಎಂದು ನಮಗೆ ತಿಳಿದಿಲ್ಲ ಅವರನ್ನು ಜಯಿಸುವುದೋ ಅಥವಾ ಅವರಿಂದ ಸೋಲುವುದೋ ಅವರನ್ನು ಕೊಂದ ನಂತರ ನಾವು ಬದುಕಲು ಬಯಸುವುದಿಲ್ಲ ಆದರೂ ಅವರು ಧೃತರಾಷ್ಟ್ರನ ಪುತ್ರರ ಪರವಾಗಿದ್ದಾರೆ ಮತ್ತು ಈಗ ಯುದ್ಧ ಭೂಮಿಯಲ್ಲಿ ನಮ್ಮ ವಿರುದ್ಧ ನಿಂತಿದ್ದಾರೆ ಮಾ सद्गमय तमसोमा ज्योतिर्गमय मृत्योर्मा अमृतं गमय ॐ शान्तिः मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिम् यत्कृपातमहं वन्दे परमानन्दमाधवम् लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु हरिः ओं तत्सत् శర్వం శ్రీ కృష్ణార్పణమస్తు థ్యాంక్ యూ ఫర్ జాయినింగ్ టుడే ఎవ్రీవన్ థ్యాంక్ యూ హరి ఓం థ్యాంక్ యూ ఆల్ హరి ఓం